नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अध सप्तविंशतितमोऽध्यायः। नारद उवाच इत्थं पुरञ्जनं सर्द्यर् ईशमानीय विभ्रमैः पुरञ्जनी महाराज रेमे रमयति पतिं स राजा महिषीं राजन् सुस्नादां रुजिराननां कृतस्वस्त्ययनां तृप्ताम् अभ्यनन्ददुभागदां तयोपगूढपरिरब्धकन्दरो रघोरुं मन्त्रैरपकृष्टचेतनः न कालरं हो बुबुधे दुरत्ययं दिवानिषेधि प्रमदापरिग्रहः शयान उन्नद्धमदो महामनां महार्तल्पे महिषी भुजोपधिः तामेव वीरो मनुदे परं यद तमोभिभूतो न निजं परं यजत् यतैवं रममाणस्य कामकश्मलचेतसः क्षणार्धमिव राजेन्द्र व्यधिक्रान्तं नवं वयः तस्यामजनयत्पुत्रान् पुरञ्जन्यां पुरञ्जनः शताज्ञेकादश विराडात् व्युषोधर्थमधात्यगात् दुहित्यर्दुषोत्तरशतं पितृमातृय संस्करीः शीलौदार्यगुणोपेताः पौरञ्जस्य प्रजापते न पाञ्चालपतिपुत्रान् पितृवंशविवर्धनान् दारैः संयोजयामास दुहित्युः सदृशैर्वरैः पुत्राणां चाभवन् पुत्रा एकैकस्य शतं शतं येर्वै पौरञ्जनो वंशः पाञ्चालेषु समाधितः तेषु तद्रिक्तहारेषु गृहकोशानुजीविषु निरूढेन ममत्वेन विषयेष्वन्यबध्यत ईजे चक्रदुभिर्घोरैर्दीक्षितः पशुमारकैः देवान् पितॄन् भूतपदी नाकाकामो यथा भवान् युक्तेष्वेवं प्रमत्तस्य कुटुम्बासक्तचेतसः आससाद स वै कालो यो प्रियप्रिययोषितां चण्डवेग इति ख्यातो गन्धर्वाधिपतिर्नृप गन्धर्वास्तस्य बलिनः षष्ट्युत्तरशतत्रयं गन्धर्व्यस्तादृशीरस्य मैथुन्यश्च सितासिताः परिवृत्या विलुम्बन्ति सर्वकामविनिर्मिताम् चण्डवगानुराचरा पुरञ्जनपुरं यदा हर्तुमारेभिरे यत्र प्रत्यशेतत्प्रजागरः स सप्तभिशतैरेको विंशत्या च शतं समाः पुरञ्जनः पुराध्यक्षो गन्धर्वैर्ययुते बली क्षीयमाणे स्वसम्बन्धे एकस्मिन् बहुभिर्युधा चिन्तां परां जगामार्तः स राष्ट्रपुरबान्धवः स एव पुर्यां मधुभुङ्क्तं पञ्जालेषु स्वपार्षदैः उपनीतं बलिं गृह्णन् स्त्रीजितो नाविदद्भयम् कालस्य दुहिता काचित् त्रिलोकीं वरमिच्छति पर्यण्डन्ती न बहिर्षदन् प्रत्यनन्दन कश्चन दौर्भाग्येनात्मनो लोके विश्रुता दुर्भगेति सा या तुष्टा राजर्षयेतु वृथा तात्पूरवे वरम् कदाचिदडमाना सा ब्रह्मलोकान् महीं गतिम् वव्रे बृहद्व्रतं मानु जानती काममोहिताम् मयि संरभ्य विपुलम् अदाचावं दुसुखहं स्थातुमर्हसि नैकत्र मध्या च विमुखो मुने ततो विगत संकल्प कन्यगाय वनेश्वरं मयोपदिष्टमासाद्य वव्रे नाम्ना भयं पदिं वृषभं यवनानां त्वां वृणे वीरे स्फीतं पदिं सङ्कल्पस्त्वयि भूतानां कृतः किल च नक्ष्यतीं दाविमावनुशोचन्ति बाला सवसद विग्रहौ यल्लोकशास्त्रातोपतनं न जाति न चच्छति तथो भजस्व मां भद्र भजन्ती मे दयां कुरु एतावान् पौरुषो धर्मो यदार्थानुकम्पदे कालकन्योदितवजो निशम्य युवनेश्वरः चिकीर्षुर्देव गुह्यं सस्मितं तामभाषद मया निरूपितस्तुभ्यं पतिदारात्मसमाधिना नाभिनन्दति लोकोऽयं त्वामभद्रामसम्मदां त्वमव्यक्तगतिर्भुङ्क्ष्व लोकं कर्म विनिर्मितं याहि मे पितृनायुक्ता प्रजानाशं प्रणेष्यसि प्रज्वारोऽयं मम भ्राता
त्वं च मे भगिनी भव चराम्युग्भाभ्यां लोकेऽस्मिन् अव्यक्तो भीमसैनिकः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने सप्तविंशतितमोऽध्यायः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते।